रे सुदानंद गोविंद माधव सच्चिदानंद नारायण हरि। वयं गतसप्ताहे एकादश अध्याये एकपञ्चाशत्तम श्लोकपर्यन्तं पठितवन्तः। इदानीं द्विपञ्चाशत्तमश्लोकं पश्यामः। श्रीभगवानुवाच सुदर्शमिदं रूपं दृष्टवानसि यन्मम देवा अप्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः। श्रीभगवानुवाच सुदुर्दर्शमिदं रूपं सुदुर्दर्शमिदं रूपं दृष्टवान् असि यन्मम देवा अप्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः। सर्वे मिलित्वा पठामः। सुदुर्दर्शमिदं रूपं दृष्टवानसि यन्मम देवा अप्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः। सुदुर्दर्शं पदच्छेदः इदं रूपं सुदुर्दर्शम् इदं रूपं दृष्टवान् असि यत् मम। सुदुर्दर्शम् इदं रूपं दृष्टवानसि यन्मम देवाः अपि अस्य रूपस्य देवा अप्यस्य रूपस्य देवाः अपि अस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः नित्यं दर्शनकाङ्क्षिणः इत्येव पदानि। सुदुर्दर्शम् इदं रूपं दृष्टवान् असि यत् मम देवाः अपि अस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः। पदार्थः सुदुर्दर्शं द्रष्टुं कठिनं सरलतया द्रष्टुं न शक्यते इत्यर्थः। सुदुर्दर्शं दुर्दर्शमस्ति कथं दुर्दर्शमस्ति इत्युक्ते द्रष्टुम् अत्यन्तं सरलं नास्ति, द्रष्टुम् अति कठिनमस्ति। किम् इदं रूपम् एतादृश स्वरूपं तदेव भवान् इदानीं दृष्टवान्, भवान् इदानीम् अवलोकितवान्, भवान् अनुभूतवान्, भवान् ज्ञातवान् इत्यर्थः। असि यत् मम द्रष्टुं कठिनं यत् स्वरूपम् अस्ति तदेव भवान् इदानीम् अवलोकितवान्, तदेव भवान् इदानीम् अनुभूतवान् इति भगवान् अर्जुनस्य समीपं वदति। देवाः अपि इत्युक्ते सुराः, देवाः अपि
अस्य रूपस्य एतस्य आकारस्य नित्यं सततं दर्शनकांक्षिणः दर्शनाभिलाषिणः देवाः अपि नित्यम् एतादृशं रूपं द्रष्टुम् इच्छन्ति, किन्तु ते पश्यन्ति वा न, ते अपि तदर्थं प्रयत्नं कुर्वन्ति इत्यर्थः। पश्यतु तस्य अन्वयः। सुदुर्दर्शं मम यत् इदं रूपं दृष्टवान् असि अस्य रूपस्य देवाः अपि नित्यं दर्शनकांक्षिणः। सामान्यः अर्थः कः? तात्पर्यं मम यद् रूपं दृष्टवान् असि एतत् अतीव द्रष्टुं कठिनमस्ति, द्रष्टुं कठिनम् अस्ति एतद् रूपं। मदीयम् एतद् रूपं द्रष्टुं देवाः अपि सर्वदा इच्छुकाः भवन्ति। देवाः अपि सर्वदा एतद् रूपं द्रष्टुम् इच्छुकाः, तदर्थं ते प्रयत्नरताः सन्ति। तादृशं रूपमेव भवान् इदानीं दृष्टवान्, इदानीं भवान् अनुभूतवान् इति सामान्य अर्थः। शाङ्कर भाष्ये भगवत्पादैः किम् उच्यते इति वयं पश्यामः। सुदुर्दर्शमिदं रूपं दृष्टवानसि यन्मम देवा अप्यस्य रूपस्य नित्यं दर्शनकांक्षिणः। सुदुर्दर्शं सुष्टु दुःखेन दर्शनम् इति शाङ्करभाष्ये अर्थः दत्तः अस्ति। सुदुर्दर्शं सुष्टु दुःखेन दर्शम् अस्य इति सुदुर्दर्शम्। इदं रूपं दृष्टवान् असि यत् मम देवाः अपि अस्य मम रूपस्य नित्यं सर्वदा दर्शनकांक्षिणः दर्शनेप्सवः अपि न त्वम् इव दृष्टवन्तः न द्रक्ष्यन्ति च इति अभिप्रायः। कस्मात् केन कारणेन तादृशं वदति इति शाङ्करभाष्ये प्रश्नः। इत्युक्ते भगवान् उक्तवान् भवता इदानीं यद् रूपं दृष्टं देवाः अपि सर्वदा तदर्थमेव प्रयत्नरताः, ते द्रष्टुमिच्छन्ति, किन्तु भवान् कथम् अनुभूतवान्, कथं दृष्टवान्, तादृशरूपेण ते अपि न पश्यन्ति, ते अग्रे अपि तादृशरूपेण द्रष्टुं न शक्नुवन्ति। तस्य कारणं किम् इति पृष्ट्वा शाङ्करभाष्यं सः अत्र पृच्छति। पश्यतु, सुदुर्दर्शं सुष्टु इत्युक्ते कः अर्थः? दुःखेन दर्शनम् अस्य इति सुदुर्दर्शम् इदं रूपं दृष्टवानसि यद् मम देवाः अपि अस्य मम रूपस्य नित्यं सर्वदा दर्शनकांक्षिणः दर्शनेप्सवः अपि न त्वम् इव दृष्टवन्तः न द्रक्ष्यन्ति च इति अभिप्रायः। अनन्तरं कस्मात् इति एकः प्रश्नः। अग्रिम श्लोके तस्य उत्तरं स्यात् किल? पश्यामः। नाहं वेदैर्न तपसा न दानेन न चेज्यया शक्य एवं विधो द्रष्टुं दृष्टवानसि मां यथा। तस्य कारणं वदति।
നാഹം വേദൈർന തപസാ ന ദാനേന ന ചേജ്യയാ ശക്യ ഏവം വിധോ ദ്രഷ്ടും ദ്രഷ്ടവാൻ അസി മാം യഥാ. പദച്ഛേദഃ നാഹം ന അഹം വേദൈഹി ന തപസാ ന ദാനേന ന ച ഇജ്യയാ ന ചേജ്യയാ ന ച ഇജ്യയാ ശക്യഃ ഏവം വിധഃ ദ്രഷ്ടും ദൃഷ്ടവാൻ അസി മാം യഥാ. പശ്യതു പദച്ഛേദഃ ന അഹം വേദൈഹി ന തപസാ ന ദാനേന ന ച ഇജ്യയാ ശക്യഃ. കിമർത്ഥം? ഏവം വിധഃ ദ്രഷ്ടും ദൃഷ്ടവാൻ അസി മാം യഥാ ഇതി പദച്ഛേദ. പദാർത്ഥഃ ന അഹം അഹം ഏവം ദ്രഷ്ടും ന ശക്യഃ ഇതി ഏവ ന അഹം വേദൈഹി ഇത്യുക്തെ നിഗമൈഹി ശാസ്ത്രൈഹി ചത്വാരഃ വേദാः സന്തി തൈः വേദൈഹി അഥവാ ന തപസാ തപശ്ചര്യയാ വാ ന ദാനേന ഭിന്ന ഭിന്ന വസ്തൂനാം ദാനേന വാ വിതരണേന വാ ന ച ഇജ്യയാ ഇജ്യയാ ഇത്യുക്തെ യജ്ഞേന യജ്ഞേന വാ അപ്പൊ യജ്ഞേന വാ ദാനേന വാ തപസാ വാ വേദാധ്യയനേന വാ ശക്യഃ അർഹഃ ന അർഹഃ ഇത്യുക്തെ അർഹഃ നാസ്തി. ഏവം വിധഃ ഏവം പ്രകാരഃ ദ്രഷ്ടും അവലോകയിതും അനുഭോക്തും ദൃഷ്ടവാൻ അവലോകിതവാൻ അഥവാ വിലോകിതവാൻ അസി ഭവാൻ മാം യഥാ യേന പ്രകാരേണ. യേന പ്രകാരേണ ഭവാൻ മാം അനുഭൂതവാൻ താദൃശരീത്യാ ദേവാः അപി മാം ദ്രഷ്ടും ന ശക്നുവന്തി. കാരണം കിം? ശാസ്ത്രാധ്യയനേന വാ തപശ്ചര്യയാ വാ ദാനേന വാ യജ്ഞേന വാ താദൃശം ദർശനം ന ഭവതി ഇത്യർത്ഥഃ. അന്വയഃ അഹം ഏവം വിധഃ വേദൈഃ ന തപസാ ന ദാനേന ന ഇജ്യയാ ച ന ദ്രഷ്ടും ശക്യഃ യഥാ മാം ദൃഷ്ടവാൻ അസി. ഭവാൻ യഥാ മാം ദൃഷ്ടവാൻ താദൃശരൂപേണ അന്യൈഃ ദേവൈഃ അപി മാം ദ്രഷ്ടും ന ശക്യത്തെ ഇത്യർത്ഥഃ. മനുഷ്യാണാം അപേക്ഷയാ ദേവാനാം കാലഃ അധികഃ തേ തു താവന്തി വർഷാണി തേ ഭഗവതഃ ഉപാസനാം കർത്തും ശക്നുവന്തി. മനുഷ്യാണാം ആയുഃ അല്പഃ കിന്തു ദേവാനാം തു തത്തു ബഹു അധികമസ്തി തദാപി തേ മാം ദ്രഷ്ടും ന ശക്നുവന്തി ഇത്യർത്ഥഃ. കീദൃശം രൂപം ദ്രഷ്ടും ന ശക്നുവന്തി? ഭവാൻ അധുനാ കീദൃശ അനുഭവം പ്രാപ്തവാൻ താദൃശ അനുഭവഃ ന ഭവതി ഇത്യർത്ഥഃ. കേന കേന ന ഭവതി? വേദാധ്യയനേന ന ഭവതി. ചതുർണാം വേദാനാം അധ്യയനേന ഋഗ് യജുഃ സാമ അഥർവ വേദാനാം അധ്യയനേന അഥവാ ഭിന്ന ഭിന്ന രീത്യാ തപസ അഥവാ ഭിന്ന ഭിന്ന വസ്തൂനാം ദാനേന വിവിധ പ്രകാര യജ്ഞൈഃ മാം ദ്രഷ്ടും ന ശക്യത്തെ. കീദൃശം ദർശനം ന ഭവതി? യഥാ ഭവാൻ
अधुना दृष्टवान् तादृशरूपं द्रष्टुं न शक्यते इत्यर्थः। विराट् रूपं द्रष्टुं न शक्यते इत्यर्थः। तस्य विवरणं शङ्करभाष्ये अथवा तात्पर्यं पश्यामः। अहम् एवं प्रकारः निगमैः तपसा वितरणेन यज्ञेन च द्रष्टुं न शक्यः। येन प्रकारेण मां दृष्टवान् असि। भवान् येन प्रकारेण कीदृश अनुभवं प्राप्तवान् अधुना, तादृश अनुभूतिः, तादृशः अनुभवः वेदाध्ययनेन वा तपसा वा यज्ञेन वा दानेन वा न भविष्यति इति भगवान् अस्मिन् श्लोके वदति। शङ्करभाष्ये कथं विवरणं करोति? नाहं वेदैर्न तपसा न दानेन न चेज्यया शक्य एवं विधो द्रष्टुं दृष्टवानसि मां यथा न अहं वेदैः। तत्र विवरणं करोति भाष्ये। ऋग्यजुस्सामाथर्ववेदैः चतुर्भिः अपि न तपसा उग्रेण चान्द्रायणादिना तपसेन न दानेन गोभूहिरण्यादिना न च इज्जया यज्ञेन पूजया वा शक्यः। एवं विधो यथा दर्शित प्रकारो द्रष्टुं दृष्टवान् असि मां यथा त्वं कथं पुनः शक्यः इति उच्यते। किं वदति अत्र? ऋग् यजुस् साम अथर्व चतुर्णां वेदानां मध्येनेन वा चान्द्रायणादि उग्र तपसा वा पशु इत्युक्ते धेनु भूमि स्वर्णम् इत्यादि दानैः वा याग पूजा इत्यादि अनुष्ठानैः वा यदा भवान् अधुना मां प्राप्तवान् तादृशरीत्या द्रष्टुं न शक्यते इति अत्र वदति भाष्ये अपि। एकवारमपि पश्यतु। न अहं वेदैः इत्युक्ते ऋग्यजुस्साम वेदैः साम ऋग्यजुस्सामाथर्ववेदैः चतुर्णां वेदानामपि नामानि अत्र उक्तानि। चतुर्भिः अपि न तपसा इति उक्तम्। एकस्य विधस्य एकप्रकारस्य इत्युक्ते उग्रतपः अस्ति चान्द्रायणादि व्रतं चान्द्रायणादि तपः तेन वा अथवा दानेन कथं गोदानं भूदानं हिरण्यदानं स्वर्णदानं गोभूहिरण्यादिना न इज्जया न च इज्जया यज्ञेन अथवा पूजया वा किं कर्तुं न शक्यते। एवं विधो यदा दर्शित प्रकारो इदानीं मया भवते दर्शनं दत्तं खलु तादृशरूपेण द्रष्टुं भवान् यदा दृष्टवान् असि तादृशरूपेण द्रष्टुं मां यदा त्वं दृष्टवान् तादृशरूपेण अन्यैः द्रष्टुं न शक्यते पुनः शक्यः इति उच्यते। कथं पुनः शक्यः, कथं तादृशरूपेण पुनः द्रष्टुं शक्यः इति वदति। तदेव तस्य सामान्यः अर्थः। भगवन्तम् एतादृशरूपेण अनुभोक्तुं न शक्यते इत्यर्थः। अग्रिमश्लोकं पश्यामः। सामान्यकार्यं पूर्वं यदुक्तं तदेव पुनः पुनः स्पष्टं करोति विवरणविस्तृतरीत्या। भक्त्या त्वनन्यया शक्य अहमेवं विधोऽर्जुन ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परन्तप। पश्यतु कथं द्रष्टुं शक्यते इति वदति अत्र। भक्त्या त्वनन्यया
त्वनन्यया शक्य अहमेवं विधोऽर्जुन ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परन्तप। सविस्तरं वदति कथं द्रष्टुं शक्नुमः। श्लोकं पठामः मिलित्वा। भक्त्या त्वनन्यया शक्य अहमेवं विधोऽर्जुन ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परन्तप। तत्र पदानि भक्त्या तु अनन्यया इति अस्ति। तु अनन्यया शक्यः अहम् एवं विधः अर्जुन अहमेवं विधोऽर्जुन अहम् एवं विधः अर्जुन ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परन्तप। पृथक् पृथक् पदानि एव तत्र सन्ति। पश्यतु पदानि भक्त्या तु अनन्यया शक्यः अहम् एवं विधः अर्जुन ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परन्तप। पदार्थः भक्त्या कथं भगवन्तं द्रष्टुं शक्यते इति वदति। एकः एव मार्गः प्रेम्णा अति उत्तमरीत्या यस्य अन्तरङ्गे भगवतः उपरि प्रेम भवति भक्तिः भवति तेन एव द्रष्टुं शक्यते। तु अनन्यया परमया तस्य परमभक्त्या इत्यर्थः शक्यः अर्हः अहं भगवान् एवं विधः एवं प्रकारः अर्जुन एतादृशरीत्या माम् अनुभोक्तुं कः केन प्रकारेण मम अनुभवः भवति तेषाम् अनन्यया भक्त्या ज्ञातुं वेदितुम् अवगन्तुं द्रष्टुं च अनुभोक्तुम् अवलोकितुं च तत्त्वेन परमार्थतः प्रवेष्टुं च प्राप्तुं च परन्तप। शत्रुतापनः शत्रुतापन हे शत्रुतापन शत्रूणाम् अन्तरङ्गे तापोत्पादनं करोति अर्जुनः। तस्य दर्शनमात्रेण अन्येषां तादृश भीतिः भवति इत्यर्थः। पदानाम् अर्थः दृष्टः अन्वय परन्तप हे अर्जुन अहम् अनन्यया भक्त्या तु एवं विधः तत्त्वेन ज्ञातुं द्रष्टुं च प्रवेष्टुं च शक्यः। सामान्यः अर्थः तात्पर्यमेवमस्ति। शत्रुतापन अर्जुन अर्जुनं कथम् आह्वयति अत्र शत्रुतापन शत्रूणाम् अन्तःकरणे तापोत्पादनं कर्तुं शक्तः अस्ति सः। केवलं तस्य सान्निध्यमात्रेण युद्धक्षेत्रे तस्य दर्शनेन एव शत्रूणाम् अन्तःकरणे तापोत्पादनं भीति उत्पादनं भवति। हे अर्जुन अहं परमया भक्त्या तु अचञ्चल भक्तिः परम भक्तिः यदा भवति तेन एकेन एव मार्गेण एवं प्रकारः तत्त्वतः वेदितुम् एतादृशरीत्या मम अवगमनं मां द्रष्टुम् अथवा मां प्राप्तुं बहुविधरीत्या तस्य अर्थकथनं भवति। पश्यतु वेदितुं द्रष्टुं प्राप्तुं सर्वस्यापि सा स्पष्टतया वदति। मम अनुभवः मम अनुभूतिः मम पूर्ण अवगमनं
भवतः एतादृशरीत्या एव भवति। केन प्रकारेण न भवति इति पूर्वमुक्तं। वेदपठनैः वा विविध दानैः वा अत्युग्रतपसा वा भवान् भिन्न भिन्न वस्तूनां दानेन वा मां संपूर्णतया भवान् अनुभोक्तुं न शक्नोति। तदर्थं भवता किं करणीयं? प्रेम्णा एव परमया भक्त्या एव संपूर्ण समर्पणेन एव पूर्ण समर्पणेन एव भवान् एतादृशं ज्ञातुम् एतादृशं वेदितुम् अथवा द्रष्टुम् इत्युक्ते अनुभोक्तुम् अथवा प्राप्तुं च शक्यः न अन्येन उपायेन। अन्य कोऽपि मार्गः तदर्थं नास्ति इति स्पष्टतया भगवान् अत्र वदति। पश्यामः शाङ्करभाष्ये भगवान् किं वदति? भक्त्या त्वनन्यया शक्य अहमेवं विधोऽर्जुन ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परन्तप। भक्त्या तु किं विशिष्टया इति आह। शाङ्करभाष्ये भगवान् प्रथमतया एव भक्ति तस्य प्राधान्यं बोधयति। पश्यतु, भक्त्या तु किं विशिष्टया इति आह। अनन्यया अपृथक्भूतया भगवतः अनन्य इत्युक्ते भगवतः अन्यत्र पृथक् न कदाचिदपि या भवति सा तु अनन्यभक्ति। अनन्यभक्त्या एव द्रष्टुं शक्यते इति उक्तं खलु। तत् किम् इति वदति? भगवती एव सदा सर्वदा तस्य चिन्तनं स्मरणं समर्पणं प्रयत्नः सर्वम् अन्यत्र कुत्रापि अन्यत् किमपि न भवति। भक्त्या तु किं विशिष्टया इति अत्र वदति इति प्रथमम् उक्त्वा भगवान् तस्य विवरणं करोति। अनन्यया अपृथक्भूतया भगवतः अन्यत्र पृथक् न कदाचिदपि या भवति सा तु अनन्यभक्तिः। सर्वैः अपि किं भवति? करणैः सर्वैः अपि करणैः वासुदेवात् अन्यत् न उपलभ्यते यया सा अनन्या भक्ति। अनन्या भक्ति किम् इति वदति? सर्वविध अवयवैः सर्वविध करणैः अपि वासुदेवाद् अन्यः किमपि नास्ति इति विचिन्त्य या भक्तिः भवति तया भक्त्या एव इत्युक्ते अनन्यया भक्त्या एव तया अनन्यया भक्त्या एव शक्यः। किं शक्यः? अहम् एवं विधो रूप प्रकारः मम एतादृश रूपं विश्वरूपं हे अर्जुन ज्ञातुं शक्यते। शास्त्रतो द्रष्टुं च साक्षात्कर्तुं तत्त्वेन तत्त्वतः प्रवेष्टुं च मोक्षं च गन्तुं परन्तप। तत्त्वेन प्रवेष्टुम् इत्युक्ते मोक्षं ज्ञातुम् अवगन्तुम् अनुभोक्तुं शक्यते इत्यर्थः। स्पष्टतया शाङ्करभाष्ये भगवान् तस्य विवरणं करोति। पश्यतु, द्रष्टुं प्रवेष्टुं गन्तुम् इत्युक्ते भगवन्तं प्रथमं साक्षात्कर्तुं तदनन्तरं भगवतः विषये सदा सर्वदा मननं कर्तुम् इत्युक्ते तत्त्वविचारैः मननं कर्तुम् अन्ततो गत्वा
भगवती लयं प्राप्तुं मोक्षं प्राप्तुं च शक्यते इत्यर्थः। तत् केन शक्यते इति वदति भक्त्या एव शक्यते। कीदृशभक्त्या? विशिष्टया भक्त्या एव शक्यते। हे परन्तप भगवन्तं विना अन्यत्र कुत्रापि भक्तिः न भवेत्। अनन्या भक्तिः सर्वकरणैः सर्वेन्द्रिय मनोबुद्ध्यादिभिः वासुदेवः एव सर्वम् इति चिन्तनम्। तेन एकेन एव मार्गेण तादृश अनन्या भक्तिः अस्ति खलु, तेन एव विश्वरूप दर्शनं शास्त्रोक्तरीत्या विधिवत् परमात्मनि साक्षात्कारं मोक्षं प्राप्तुं शक्यते इत्यर्थः। स्पष्टतया भगवन्तम् अनुभोक्तुं शक्यते इति वदति। पश्यतु, भगवतः भिन्न भिन्न रूपाणि प्रथमतया विवरणं कृतवन्तः। तत्सर्वं द्रष्टुं शक्यते, किन्तु सर्वचराचरेषु जगति सर्वत्र सर्वप्राणिषु जन्तुषु सर्वत्रापि भगवतः एव सान्निध्यम् अनुभोक्तव्यम्। तदा एव विश्वरूपं भवान् अनुभोक्तुं शक्नोति। विश्वे प्रपञ्चे तस्य विराट् स्वरूपं तदेव विश्वरूपं। तद् कथम् अवगन्तव्यमस्ति? सर्वचराचरेषु भगवान् एव अस्ति, सर्वत्र भगवतः एव सान्निध्यम् अस्ति, न केवलम् एकस्मिन् रूपे। सर्वत्र भगवतः सान्निध्यं द्रष्टुम् इत्युक्ते अत्र कः अर्थः? अनुभोक्तुं भवान् अधुना शक्तवान्। तत् तावत् सरलं नास्ति। इत्युक्ते किं तत्? सर्वत्र भगवन्तम् एव द्रष्टुं शक्नोति चेत् सर्वं भगवान् एव इति यदा अवगच्छति, अहम् इति पृथक् नास्मि, मयि अपि अथवा अत्र विद्यमान सर्व वस्तुषु अपि समान चैतन्यमेव भगवान् एव अस्ति इति अवगमनं, ज्ञानम्, अनुभवः यदा भवति तदा एव विश्वरूप अनुभूतिः भविष्यति। तत् तावत् सरलं नास्ति। तदर्थम् एकः एव मार्गः, अनन्यभक्ति। इत्युक्ते सर्वत्र भगवान् एव, सर्वचराचरेषु सदा सर्वदा भगवन्तम् एव द्रष्टुं यः प्रयत्नं करोति, यः तादृशरीत्या मननं करोति, प्रथमं श्रुतवान् सर्वत्र भगवान् अस्ति इति श्रुतवान्, तदनन्तरं तदेव मननं कृत्वा स्व अनुभवे अनुभूति यदा प्राप्नोति, तादृशैः एव भगवतः विराट् स्वरूपस्य दर्शनं शक्यम्, अथवा विराट् स्वरूपं द्रष्टुं शक्नोति। तादृशजनाः एव अनुभवं प्राप्नुवन्ति। तत् तावत् सरलं नास्ति। तदर्थम् एकः एव उपायः अस्ति, सः उपायः एव अनन्यभक्ति। कंडीशनल भक्ति न, संपूर्ण समर्पणं, टोटल डेडिकेशन, संपूर्णं भगवती समर्प्य भगवान् एव सर्वत्र इति यदा दर्शनं करोति, यदा दर्शनं प्राप्नोति, तदा एव विराट् अनुभूतिः भविष्यति इति श्लोकेऽस्मिन् वदति। तोपि केवलम् एकः एव श्लोकः अस्ति,
तस्यापि श्लोकस्य अध्ययनं कुर्मः। एवम् एतस्य अध्यायस्य परिसमाप्तिः भवति। मत्कर्म कृन् मत्परमो मद्भक्तः संगवर्जितः निर्वैरः सर्वभूतेषु यः समामेति पाण्डव। पश्यतु कथं समापयति। अस्मिन् श्लोके सर्वमपि भगवान् एव इति पुनः स्पष्टम् अस्मान् बोधयति। श्लोकं पठामः। मत्कर्म कृन्मत्परमो मद्भक्तः संगवर्जितः निर्वैरः सर्वभूतेषु यः समामेति पाण्डव। मत्कर्म कृत् पदच्छेदः। मत्कर्म कृत् मत्परमः मद्भक्तः। पश्यतु मत्कर्म कृन्मत्परमो मद्भक्तः संगवर्जितः। कथं पदच्छेदं कुर्मः। मत्कर्म कृत् मत्परमः मद्भक्तः संगवर्जितः निर्वैरः सर्वभूतेषु यः सः मामेति माम एति पाण्डव। हे पाण्डव, अर्जुनम् इदानीं पाण्डव इति आह्वयति। पाण्डवः इत्युक्ते पाण्डुपुत्रः इति एकः अर्थः। अथवा पाण्डुवर्णः श्वेतवर्णः इत्युक्ते शुद्धः इत्यर्थः। संपूर्णं शुद्धिं प्राप्तवान् इति अर्थः। पदार्थः मत्कर्म कृत् यः मम कृते कर्म करोति। सर्वविध कर्म अपि कार्याणि अपि मम कृते इति विचिन्त्य यः करोति, यत् किमपि सः करोतु तत्सर्वं नारायणे यदा समर्पयति, सर्वं मम कृते किमपि नास्ति, सर्वं भगवदर्पणरीत्या यः करोति तदेव मत्कर्म कृत् यः मम कृते कर्म करोति। अनन्तरं मत्परमः मन्निष्ठः, तस्य निष्ठा मयि एव तस्य निष्ठा। अनन्तरं मद्भक्तः, सः मम सेवकः मम भक्तः, मम कृते एव सर्वविधकार्यमपि सः करोति। संगवर्जितः, एतत् सर्वमस्ति चेदपि तेन कीदृशेन भवितव्यं। विषयसङ्गरहितः, कुत्रापि तस्य संगः न भवेत्, विषयेषु तस्य संगः न भवेत्। निर्वैरः, सः कीदृशः भवेत्। द्वेषवर्जितः, द्वेषरहितः, अन्येषाम् उपरि द्वेषः न भवेत्। सर्वभूतेषु सर्वप्राणिषु द्वेषरहितः भवेत्। यः तादृशः जनः अस्ति सः माम् एति, सः मम अवगमनं प्राप्नोति, सः माम् उपगच्छति, सः माम् एव प्राप्नोति। हे पाण्डव, हे अर्जुन, हे शुद्धात्मा, भवान् मां दृष्टवान् अथवा माम् अनुभूतवान्, मां प्राप्तवान्। कारणं किम्? आह्वानेन एव स्पष्टं करोति, भवतः अन्तःकरणशुद्धिः अभवत्, तेन कारणेन एव भवान् सरलतया मां प्राप्तवान् अस्ति इति उक्त्वा तस्य अन्वयः कः इति पश्यामः। कथं भवति। पाण्डवाः, हे पाण्डव, यः मत्कर्म कृत् मत्परमः मद्भक्तः संगवर्जितः सर्वभूतेषु निर्वैरः सः माम् एति।
सः मां प्राप्नोति इति वदति। तस्य सामान्य तात्पर्यं किमस्ति? हे अर्जुन, यः जनः मम कृते कर्म करोति, मम कृते निष्ठावान् च अस्ति, मम सेवां च यः करोति, विषयसङ्गरहितः, सर्वप्राणिषु द्वेषरहितः च भवति, सः माम् अपगच्छति, माम् उपगच्छति, सः मां प्राप्नोति, सः मम समीपं प्राप्नोति, अथवा सः मयि एव लयं प्राप्नोति इत्यर्थः। कियत् सुन्दररीत्या सः तस्य वर्णनं करोति इति पश्यतु। तत्र पञ्च कार्याणि तत्र स्पष्टतया वदति। भगवतः समीपं गन्तुं प्राप्तुं किं किम् आवश्यकं? सर्वविध कर्म करणं कथं भवेत्? ईश्वरार्पणबुद्ध्या कर्म करोति। लक्ष्यं परमात्मा इत्येव सदा सर्वदा विचिन्त्य कार्यं करोति। मनसि सदा सर्वदा भक्ति, भगवती भक्ति अस्ति खलु, तस्य वर्धनं करणीयम्। अन्य कुत्रापि आसक्तिः न भवेत्। कस्योपरि अपि अथवा अन्य कुत्रापि तस्य वैरं न भवेत्, विद्वेषः न भवेत्। एतादृशानि पञ्चकार्याणि सन्ति चेत् भगवन्तम् अनुभोक्तुं शक्यते, मोक्षं प्राप्तुं शक्नोति। किं किम् इति वदति? सर्वविध कर्मकरणमपि ईश्वरार्पणबुद्ध्या करणीयम्। यदा कर्म करोति, कार्यं यदा करोति, तदा सर्वदापि सर्वकर्माणि अपि ईश्वरार्पणबुद्ध्या करणीयम्। परमलक्ष्यं किमिति चिन्तनीयं? परमात्मदर्शनम्, आत्मदर्शनम् एव, आत्मानुभूतिः एव मम लक्ष्यम् इति स्थापनीयम्। भगवती सदा सर्वदा भक्ति, तस्य वर्धनं करणीयम्। अन्यत्र कुत्रापि अस्माकम् आसक्तिः न भवेत्। अन्येषाम् उपरि विद्वेषः अपि न भवेत्। एतादृशानि पञ्चकार्याणि सन्ति चेत्, पञ्चमुखपद्धति इति वदति एतस्य। एतादृशरीत्या यः प्रयत्नं करोति सः मोक्षं प्राप्नोति, सः आत्मानुभवं प्राप्नोति, सः परमात्मनि लयं प्राप्नोति। तस्य विश्वरूपदर्शनं, विश्वरूपस्य अनुभूतिः, अनुभवः भवति। विराट् स्वरूपं सः पश्यति। भगवतः विराट् स्वरूपे सः अपि लयं प्राप्नोति। अहमपि तस्मिन् एव अस्ति इति यदा तस्य अवगमनं भवति, तस्मिन् सन्दर्भे, तस्मिन् विराट् स्वरूपे, विश्वरूपे एक बिन्दुः इव अहमपि अस्मि इति यदा अस्माकम् अवगमनं भवति, तदा पृथक्त्वं गच्छति किल। परमात्मा जीवात्मा इति, भगवान् अहम् इति यद् पृथक् चिन्तनमस्ति तद् गच्छति। तस्य गमनार्थं किं किं करणीयम् इति पञ्चकार्याणि उक्त्वा अध्यायम् एतत् समापयति। शाङ्करभाष्ये अपि वयं पश्यामः कथं भवति, कथं वदति। मत्कर्म गृन्मत्परमो मद्भक्तः सङ्गवर्जित, निर्वैरः सर्वभूतेषु यः स मामेति पाण्डव। पश्यतु, सः अहमेव इति वदति। कः अहमेव इति वदति? यः मत् कर्मकृत्, मदर्थं शङ्करभाष्ये वदति मत्कर्मकृत्, मदर्थं कर्म मत्कर्म तत् करोति इति मत्कर्मकृत्। तस्य सर्वविध कर्मकरणमपि
भगवतः कृते एव मत्परमः करोति भृत्यः स्वामी कर्म न तु आत्मनः परमा प्रेत्य गन्तव्य गतिरिति स्वामिनं प्रतिपद्यते अयं तु मत्कर्म कृत मामेव परमां गतिं प्रतिपद्यते इति मत्परमः मत्परमः इत्युक्ते परमगतिः अहमेव इति ज्ञात्वा यः कर्म करोति प्रथमं सर्वकर्म अपि मत्कर्म कृत इत्युक्ते किं सर्वं भगवतः कृते इत्येव कर्म करोति कर्म कार्यकरण संदर्भे कर्मकरण संदर्भे सर्वं भगवती समर्प्य सर्वं भगवतः कृते इत्येव सः करोति अनन्तरं मत्परमः करोति भृत्यः स्वामी कर्म न तु आत्मनः परमा प्रेत्य गन्तव्या गतिरिति स्वामिनं प्रतिपद्यते अयं तु मत्कर्म कृत माम एव परमां गतिं प्रतिपद्यते इति मत्परमः अहमेव परमगतिः इति विचिन्त्य सः करोति सः एव मत्परमः परागति यस्य स अयं मत्परमः यथा तथा मद्भक्तो मामेव सर्वप्रकारैः सर्वात्मना सर्वोत्साहेन भजते इति मद्भक्तः एकैकपदस्य अपि अत्र विवरणं करोति मत्कर्म इति उक्तवन्तः मत्परम इति उक्तवन्तः मद्भक्तः इति उक्तवन्तः अनन्तरं संगवर्जितो धनपुत्र मित्र कलत्र बन्धुवर्गेषु संगवर्जितः कुत्र कुत्र अस्माकं संगः भवेत् तत्सर्वं वदति धने अथवा पुत्रे अथवा मित्रे मित्राणाम् उपरि अथवा कलत्रं पत्नी उपरि अथवा बन्धूनाम् उपरि तत्र सर्वत्र संगः भवति तद् सर्वस्थानतः संगवर्जितः संगः इत्युक्ते प्रीति तस्य वर्जनं स्नेह तद्वर्जितः निर्वैरो निर्गतवैरः इत्यर्थः सर्वभूतेषु शत्रुभावरहितः एतदपि भवेत् कुत्रापि शत्रुता न भवेत् शत्रुता कारणेन संगवर्जनं न कुत्रापि शत्रुतापि न भवेत् एतादृशकार्याणि निर्वैरो निर्गतवैरः पश्यतु सर्वभूतेषु शत्रुभावरहितः आत्मनः अत्यन्तापकारप्रवृत्तेषु अपि स्वस्य उपरि यः अपकारं कृतवान् तस्य उपरि अपि वैरं न भवेत् इत्युक्ते द्वन्द्वभावः नास्ति चेत् तद् न भवति खलु अन्यः इति यदा अहम् एकः सः अन्यः इति चिन्तनं यत्र अस्ति तत्रैव वैरं भवति स्वस्यैव उपरि कथम् अस्माकं वैरं भवति तस्मात् तादृशचिन्तनम् अपि न भवेत् ईदृशो मद्भक्तः सः माम् एति अहम् एव तस्य परागति न अन्या गति काचित् भवति अयं तव उपदेशः इष्टो मया उपदिष्टः हे पाण्डव इति अर्जुनस्य समीपं वदति किं किं वदति सर्वविध कर्म अपि सर्वकर्माणि अपि मत्कृते करोति मत्कर्म कृत् एकः भृत्यः यजमानस्य कृते यदा कार्यं करोति तद् परागति इति विचिन्त्य न किन्तु अत्र भवान् कर्म मम कृते एव करोतु अहमेव प्राप्यः इति अवगच्छति अहमेव परागति इति भवान् अनुभवति
सः एव मत्परमन् मत्परमः सदा सर्वदा परिपूर्णतया उत्साहेन ममैव भजनं करोति सः एव मद्भक्तः संगवर्जितः एवं सर्वमस्ति चेदपि धने अथवा पुत्रमित्रकलत्रादि बन्धुवर्गे संगः अपि नास्ति तत्सर्वं त्यक्त्वा सर्वजन्तुषु अपि अत्यन्तं प्रेम्ण इत्युक्ते शत्रुभावं विना मम उपरि शत्रुभावेन अथवा मम उपरि ये कष्टं दत्तवन्तः तेषाम् उपरि अपि शत्रुत्वं त्यक्त्वा निर्वैरः तादृशः यः अस्ति हे पाण्डव हे अर्जुन हे शुद्धात्मा सः मामेव प्राप्नोति तस्य अन्यगतिः नास्ति एतदेव मम इष्ट उपदेशः भवतः कृते अहम् अत्यन्तप्रीत्या सन्तोषेण एतत् उपदेशं ददामि इति भगवान् अत्र शाङ्करभाष्ये अपि विवरणं करोति एवं भगवद्गीतायाः शाङ्करभाष्यसहितं विश्वरूपदर्शनम् इति 11 वयम् अत्र समापयामः। इदानीं 11 समाप्तः। अग्रे वयं 12 किल सर्वे जानन्ति भक्तियोगः अत्यन्तं सरलमस्ति तस्य अध्ययनं कुर्मः किन्तु तस्य अध्ययनात् पूर्वं यदा यदा वयं